ॐ श्री गुरुभ्यो नमः। शुक्लांबरधरौ विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुर्साक्षात् परं ब्रह्म तस्मै श्री गुरवे नमः। सरस्वती नमस्तुभ्यं वरदे कामरूपिणीं विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा। अथ ध्यानं पीताम्बरं करविराजितशङ्खचक्रकौमोदकी सरसिजं करुणासमुद्रं राधासहायमतिसुन्दरमन्दहासं वातालयेशमनिशं हृदि भावयामि। ॐ श्री गुरुभ्यो नमः। ॐ नमो भगवते वासुदेवाय। ॐ श्री कृष्णाय परब्रह्मणे नमः। अथ श्रीमन्नारायणीयम् अथ प्रथमं दशकम् प्रथमं स्कन्दं श्रीभगवद्महिमानुवर्णनम् सान्द्रानन्दावबोधात्मकमनुपमितं कालदेशावधिभ्यां निर्मुक्तं निगमशतसहस्रेण निर्भास्यमानम् अस्पष्टं दृष्टमात्रे पुनरुरुपुरुषार्थात्मकं ब्रह्म तत्त्वम् तत्तावद्भाति साक्षात् गुरुपवनपुरे हन्तभाग्यं जनानाम्। एवं दुर्लभ्य वस्तुन्यपि सुलभतया हस्तलब्धे यदन्यत् तन्वा वाचा धिया वा भजति बत जन क्षुद्रतैव स्फुटेयम्। एते तावद्वयन्तु स्थिरतरमनसा विश्वपीडापहत्यै निःशेषात्मानमेनं गुरुपवनपुराधीशमेवाश्रयामः। सत्यै यत्तत्पराभ्याम् अपरिकलनतो निर्मलं तेन तावत् भूतैर्भूतेन्द्रियैस्ते वपुरिति बहुशः श्रूयते वासवाक्यम्। तत्स्वच्छत्वाद्यदच्चादितपरसुखचिद्गर्भनिर्भासरूपम् तस्मिन् धन्या रमन्ते श्रुतिमतिमधुरे सुग्रहे विग्रहे ते निष्कम्पे नित्यपूर्णे निरवधि परमानन्दपीयूषरूपे निर्लीनानेकमुक्ता वलिसुभगतमे निर्मलब्रह्म सिन्धौ कल्लोलोलासतुल्यं खलु विमलतरं सत्त्वमाहुस्तदात्मा कस्मान्नो निष्कलस्त्वं सकल इति वचस्त्वत्कलास्वेव भूमन् निर्व्यापारोऽपि निष्कारणमजभजसे यत्क्रियामीक्षणाख्यां तेनैवोदेति लीना प्रकृतिरसति कल्पापि कल्पादिकाले तस्या संशुद्धमंशं कमपि तमतिरोधायकं सत्त्वरूपम् सत्त्वं धृत्वा दधासि स्वमहिमविभवा कुण्ठवैकुण्ठरूपम् तत्ते प्रत्यग्रधारा धरललितकला यावलीकेलिकारम् लावण्यस्यैकसारं सुकृतिजनदृशां पूर्णपुण्यावतारम् लक्ष्मी निःशङ्कलीला निलयनममृतस्यन्दसन्दोहमन्तः
सिञ्चत् सञ्चिन्तकानां वपुरनुकलये मारुतागारनाथ कष्टा ते सृष्टिचेष्टा बहुतर भव केदावहा जीवपाचाम् इत्येवं पूर्वमालोचितमजितमया नैव मध्याभिजाने नो चेज्जीवा कथौ वा मधुरतरमिदं त्वद्वपुश्चित्रसार्द्रम् नेत्रैः श्रोत्रैश्च पीत्वा परमरससुधां बोधिपूरे रमेरन् नम्राणां सन्निधत्ते सततमपि पुरस्तैरनभ्यर्थितानभ्यर्तान् कामानजस्रम् वितरति परमानन्दसान्द्रां गतिं च इत्थन्निःशेषलभ्यो निरवधिकफलः पारिजातो हरे त्वम् क्षुद्रन्तं चक्रवाटी द्रुममभिलषति व्यर्थमर्थिर्व्रजोऽयम् कारुण्यात् काममन्यन् ददति खलु परे स्वात्मदस्तौ विशेषात् ऐश्वर्याधीशतेऽन्ये जगति परजने स्वात्मनोऽपीश्वरस्त्वम् त्वय्युच्चैरारमन्ति प्रतिपदमधुरे चेतनास्फीतभाग्याः त्वं चात्मा राम एवेत्यतुलगुणगणा धारशौरे नमस्ते ऐश्वर्यं शङ्कराधीश्वरविनिमयमनं विश्वतेजोहराणां तेजःसंहारि वीर्यं विमलमपि यशो निःस्पृहैश्चोपगीतम् अङ्गासङ्घा सदा श्रीरखिलविधसि न क्वापि ते सङ्गवार्ता तद्वातागारवासिन् मुरहर भगवच्चब्दमुख्याश्रयोऽसि इति श्रीमन्नारायणीये भगवन्महिमानुवर्णनं नाम प्रथमं दशकं समाप्तं नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते अथ द्वितीयं दशकं भगवद्रूपवर्णनम् सूर्यस्पर्धि किरीटमूर्ध्वतिलकप्रोद्भासि फालान्तरम् कारुण्याकुलनेत्रमाद्रहसितो लासं सुनासापुटम् गण्डोद्यन्मकराभकुण्डलयुगं कण्ठोज्ज्वलत्कौस्तुभम् त्वद्रूपौ वनमाल्यहारपटलश्रीवत्सदीप्तं भजे केयूराङ्गदकङ्कणोत्तममहा रत्नाङ्गुलीयाङ्कितः श्रीमद्बाहुचतुष्कसङ्गतगदा शङ्खारिपङ्केरुहाम् काञ्चित् काञ्चन काञ्चिलाञ्छितलसत्पीताम्बरालम्बिनीम् आलम्बे विमलाम्बुजद्युतिपदां मूर्तिं तवातिच्छिदम् यत्रैलोक्यमहीयसोऽपि महितं सम्मोहनं मोहनात् कान्तन् कान्तिनिधानतोऽपि मधुरं माधुर्यधुर्यादपि सौन्दर्योत्तरतोऽपि सुन्दरतरं तद्रूपमाश्चर्यतोऽप्याश्चर्यं भुवनेन कस्य कौतुकं पुष्णाति विष्णो विभो तत्तादृङ्मधुरात्मकं तव वपुः सम्प्राप्य सम्पन्मयी सा देवी परमोत्सुका चिरतरं नास्ते स्वभक्तेष्वपि तेनास्या बत कष्टमच्युत विभो त्वद्रूपमानोज्ञक प्रेमस्थैर्यमयाद चापलबला
चापल्यवार्तोऽधभूत् लक्ष्मीस्तावकरामणीयकहृतैर्व्येयं परेष्वस्थिरे यस्मिन्नन्यदपि प्रमाणमधुना वक्ष्यामि लक्ष्मीपते एत्वध्यानगुणानुकीर्तनरसा सक्ता हि भक्ता जनाः तेष्वेषा वसति स्थिरैव दहित प्रस्तावदत्तादरा एवं भूतमनोज्ञता नवसुधा निष्यन्दसन्दोहनम् त्वद्रूपं परिचिद्रसायनमयं चेतोहरं शृण्वताम् सद्यः प्रेरयते मतिं मदयते रोमाञ्चयत्यङ्गकम् व्यासिञ्चत्यपि शीतबाष्पविसरैरानन्दमूर्च्छोद्भवैः एवं भूततया हि भक्त्यभिहितो योगस्य योगद्वयात् कर्मज्ञानमयात् दृशोत्तमतरो योगीश्वरैर्गीयते सौन्दर्यैकरसात्मके त्वयि खलु प्रेम प्रकर्षात्मिका भक्तिर्निःश्रममेव विश्वपुरुषैर्लभ्या रमावल्लभा नियतस्वधर्मचरणं यत्कर्मयोगाभिधम् तद्दूरेत्यपलौ यदौपनिषदज्ञानोपलभ्यं पुनः तत्त्वव्यक्ततया सुदुर्गमतरं चित्तस्य तस्माद् विभो त्वत्प्रेमात्मकभक्तिरेव सततं स्वादीयसी श्रेयसी अत्यायासकराणि कर्मपटलान्याचर्य निर्यन्मलाः बोधे भक्तिपथे तवाप्युचितता मायान्ति किन्तावता क्लिष्ट्वा तर्कपथे परं तव वपुर्ब्रह्माख्यमन्ये पुनः चित्तार्द्रत्वमृते विचिन्त्य बहुभिः सिद्ध्यन्ति जन्मान्तरैः त्वद्भक्तिस्तु कथा रसामृतझरी सर्व निर्मज्जनेन स्वयं सिद्ध्यन्ति विमलप्रबोधपदवी मक्लेशतस्तन्वती सद्यस्सिद्धिकरी जयत्ययि विभो सैवास्तु मे त्वत्पदप्रेम प्रौढिरसार्द्रता धृततरं वातालयाधीश्वर इति श्रीमन्नारायणीये श्रीभगवद्रूपवर्णनं नाम द्वितीयं दशकं समाप्तम् नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते अथ तृतीयं दशकं भक्तस्वरूपवर्णनं भक्तिप्रार्थना च पठन्तो नामानि प्रमदभरसिन्धौ निपतिताः स्मरन्तो रूपन्ते वरद कथयन्तो गुणकथाः चरन्तो ये भक्तास्त्वयि खलु रमन्ते परममून् अहं धन्यान् मन्ये समधिगत सर्वाभिलषितान् गदक्लिष्टं कष्टं तव चरणसेवारसभरेऽप्यनासक्तं चित्तं भवति बत विष्णो हृदयाम् भवत्पादाम्भोजस्मरणरसिको नाम निवहान् अहं गायं कुहचन बिभत्स्यामि विजने कृपा ते जाता चेत् किमिव न हि लभ्यन्तनुभृताम् मदीयक्लेशौघप्रशमनदशा नाम कियती न के लोकेऽस्मिन् निशमहि शोकाभिरहिताः भवद्भक्ता मुक्ता
सुखगतिमसक्ता विदधते मुनिप्रौढारूढा जगति खलु गूढात्मगतयः भवत्पादाम्भोजस्मरणविरजो नारदमुखाः चरन्ति शस्वैरं सततपरिनिर्भातपरचेत् सदानन्दाद्वैतप्रसरपरिमग्नाः किमपरम् भवद्भक्तिस्फीता भवतु मम सैव प्रशमयेत् अशेषक्लेशौघन्न खलु हृदि सन्देहकणिका न चेद्व्यासस्योक्तिस्तव च वचनं नैगमवचः भवेन्मिथ्यारथ्य पुरुषवचनप्रायमखिलम् भवद्भक्तिस्तावत् प्रमुखमधुरा त्वद्गुणरसात् किमप्यारूढा चेत् अखिलपरितापप्रशमनी पुनश्चान्ते स्वान्ते विमलपरिबोधयमिलन् महानन्दाद्वैतं दिशति किमतः प्रार्थ्यमपरम् विधूय क्लेशान् मे कुरु चरणयुग्मन्धृतरसं भवत्क्षेत्रप्राप्तौ करमपि च ते पूजनविधौ भवन्मूर्त्यालोके नयनमतते पादतुलसी परिघ्राणे घ्राणम् श्रवणमपि ते चारुचरिते प्रभूतातिव्यातिप्रसभचलिते मामकहृति त्वदीयन्तद्रूपं परमसुखचिद्रूपमुदीयात् उदञ्चद्रोमाञ्चो गलितबहुहर्षा शृणिबहः यथा विस्मर्यासं दुरुपशमपीडा परिभवान् मरुद्गेहाधीशत्वयि खलु पराञ्चोऽपि सुखिनः भवत्स्नेही सोऽहं सुबहु परितप्ये च किमिदम् अकीर्तिस्ते मा भूत् वरद गदभारं प्रशमयन् भवद्भक्तोत्तंसं झटिति कुरु मां कंसदमन किमुक्तैर्भूयोभिस्तव हि करुणा यावदुदीयात् अहं तावद्देव प्रहित विविधार्थप्रलपितः पुरक्लृप्ते पादे वरद तव नेष्यामि दिवसान् यथाशक्तिं व्यक्तं नतिनुति निषेवा विरचयन् इति श्रीमन्नारायणीये भक्तस्वरूपवर्णनं भक्तिप्रार्थना चेति द्वितीयं दशकम् प्रथमं स्कन्धं समाप्तम् नारायण अखिल गुरो भगवन् नमस्ते नारायण अखिल गुरो भगवन् नमस्ते अथ द्वितीयं स्कन्दं चतुर्थं दशकम् अष्टाङ्गयोगवर्णनं योगसिद्धिवर्णनं च कल्यतां मम कुरुष्व तावतीं कल्यते भवदुपासनय्यया स्पष्टमष्टविधयोगचर्यया पुष्टया श्रुतव तुष्टिमाप्नुयाम् ब्रह्मचर्यदृढतादिभिर्यमैराप्लवादिनियमैश्च पाविताः कुर्महे दृढममी सुखासनं पङ्कजाद्यमपि वा भवत्पराः तारमन्तरनुचिन्त्य सन्ततं प्राणवायुमभियम्य निर्मलाः इन्द्रियाणि विषयादथापहृत् यास्मये भवदुपासनोन्मुखाः अस्फुटे वपुषिते प्रयत्नतः धारयेमधिषणां मुहुर्मुहुः तेन भक्तिरसमन्त्ररार्द्रता
मुद्म उद् उद्वहेम भवदङ्घ्रिचिन्तकाः विस्फुटावयवभेदसुन्दरम् त्वद्वपुः सुचिरशीलनावशात् अष्टमं मनसि चिन्तयामहे ध्यानयोगनिरतास्त्वदाश्रयाः ध्यायतां सकलमूर्तिमीदृशीम् उन्मिषन्मधुरताहृतात्मनाम् रूपमान्तरम् ब्रह्मरूपमहितेव भासते तत्समास्वदनरूपिणीं स्थितिं तत्समाधिमयि विश्वनायक आश्रिताः पुनरतः परिच्युताः आरभे महि च दारणाधिकम् इत्थमभ्यसननिर्भरोल्लसत् त्वत्परात्मसुखकल्पितोत्सवाः मुक्तभक्तकुलमौलिताङ्गताः सञ्चरेम शुकनारदाधिवत् त्वत्समाधिविजये तु यः पुनर्मङ्क्षुमोक्षरसिकः क्रमेण वा योग योगवश्यमनिलं षडाश्रयैरुन्नयत्यजसु सुषुम्नयाशनैः लिङ्गदेहमपि सन्त्यजन्नथः लीयते त्वयि परे निराग्रहः ऊर्ध्वलोककुतुकीतुमूर्धतः सार्धमेव करणैर्निरीयते अग्निवासरवलक्षपक्षगैरुत्तरायणजुषा च दैवतैः प्रापितो रविपदं भवत्पराः मोदवान् ध्रुवपदान् तमीयते आस्तितोत्थमहरालये यदा शेषवक्त्रदहनोष्मणाद्रिते ईयते भवदुपाश्रयस्तदा वेदसः पदमतः परैव वा तत्र वा तव पदे तवावसन् प्राकृतिप्रलय एति मुक्तताम् स्वेच्छया खलु पुरा विमुच्यते संविभित्य जगदण्डमोजसा तस्य चक्षितिपयो महोनिलद्या यो महत्प्रकृतिः सप्तकावृत्तिः तत्तदात्मकतयान्विषन् सुखी याति ते पदमनावृतिर्विभो अर्चिरादिगतिमीदृशि व्रजन् विच्युतिर्न भजते जगत्पते सच्चिदात्मक भवद्गुणोदयान् उच्चरन्तमनिलेश पाहि माम् इति श्रीमन्नारायणीये अष्टाङ्गयोगवर्णनं योगसिद्धिवर्णनं चेति चतुर्थं दशकं समाप्तं नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते अथ पंचमं दशकं विराट पुरुषोत्पत्तिवर्णनम् व्यक्ताव्यक्तमिदं न किञ्चिदभवत् प्राक्-प्राकृतप्रक्षये मायायां गुणसाम्यरुद्धविकृतौ त्वय्यागतायालयम् नो मृत्युश्च तदामृतं च समभून्नाप्नोन स्थितिः तत्रैकस्त्वमशिष्यथाः किल परानन्दप्रकाशात्मना कालः कर्म गुणाश्च जीवनिवहा विश्वं च कार्यौ विभो चिल्लीलारतिमेयुषि त्वयि तदा निर्लीनतामाययुः तेषानैव वदन्त्यसत्त्वमहि भोः शक्त्यात्मना तिष्ठताम्
नो चेत् किं गगनप्रसूनसदृशां भूयो भवेत् सम्भवः। एवं च द्विपरार्धकालविगता वीक्षांसि सृक्षात्मिकाम् बिभ्राणे त्वयि चुक्षुभे त्रिभुवनी भावाय माया स्वयं मायातः खलु कालशक्तिरखिला दृष्टं स्वभावोऽपि च प्रादुर्भूय गुणान् विकास्य विदधुस्तस्या सहायक्रियाम् माया प्रविष्टवपुषा साक्षीति गीतो भवान् भेदैस्तां प्रतिबिम्बतो विविशिवान् जीवोऽपि नैवापरः कालादिप्रतिबोधिताथ भवता सञ्चोदिता च स्वयं माया सा खलु बुद्धितत्त्वमसृजद्योऽसौ महानुच्यते तत्रासौ त्रिगुणात्मकोऽपि च महान् सत्त्वप्रधानः स्वयं जीवेऽस्मिन् खलु निर्विकल्पमहमित्युद्बोधनिष्पादकः चक्रेऽस्मिन् सविकल्पबोधकमहन् तत्त्वौ महान् खल्वसौ सम्पुष्टं त्रिगुणैस्तमोति बहुलं विष्णो भवत्प्रेरणात् सोऽहं च त्रिगुणक्रमात् त्रिविधतामासाद्य वैकारिकः भूयस्तेजत भूयस्तेजसतामसाविति भवन् नाद्येन सत्त्वात्मना देवानिन्द्रियमानिनो घृतदिशा वातार्कपाशश्विनः वह्नीन्द्राच्युतमित्रकान् विधुविदिस् श्रीरुद्रशारीरकान् भूमन्मानसबुद्ध्यहङ्कृतिमिलच्चित्ताख्यवृत्त्यन्वितम् तच्चान्तःकरणौ विभो तव बलात् सत्त्वांश एवासृजत् जातस्तैजसतो गणस्तत्तामसांशात् पुनः तन्मात्रं नभसो मरुत्पुरपते शब्दो जनित्वद्बलात् शब्दाद् व्योम ततः ससर्जित विभो स्पर्शं ततो मारुतं तस्माद्रूपमतो महोत्थचरसं तोयं च गन्धं महीम् एवं माधव पूर्वपूर्वकलनादात्याद्यधर्मन्वितम् भूतग्राममिमं त्वमेव भगवन् प्राकाशयस्तामसात् एते भूतगणास्तथेन्द्रियगणा देवाश्च जाताः पृथक् नोषे कुर्भुवनाण्डनिर्मितिविधौ देवैरमीभिस्तदा त्वन्नानाविधसूक्तिभिर्नुत गुणस्तत्त्वन्यमुन्यन्विषन् चेष्टाशक्तिमुदीर्य तानि घटयन् ऐरण्यमण्डव्यधाः अण्डन्तत्खलु पूर्वसृष्टिसलिले तिष्ठत्सहस्रं समाः निर्बिन्धन्न कृथा चतुर्दश रूपौ विराडाह्वयम् साहस्रैकरपादमूर्ध्वनिवहैर् निःशेषजीवात्मकः निर्भातोऽसि मरुत्पुराधिपसमा त्रायस्व सर्वामयात् इति श्रीमन्नारायणीये विराट्पुरुषोत्पत्तिवर्णनं नाम पञ्चमं दशकं समाप्तम् नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते अथ
षष्ठं दशकम् विराट्देहस्य जगदात्मत्ववर्णनम् एवं चतुर्दश जगन्मयताङ्गतस्य पातालमीश तव पादतलौ वदन्ति पादोर्ध्वदेशमपि देवरसातलन्ते गुल्फद्वयं खलु महातलमद्भुतात्मन् जङ्घे तलातलमथो सुतलं च जानो किञ्चोरुभागयुगलौ वितलातले द्वे शोणीतलं छखनमम्भरमङ्गनाभिः वक्षश्च शक्रनिलयस्तव चक्रपाणे ग्रीवा ग्रीवामहस्तव मुखं च जनस्तपस्तो फालं शिरस्तव समस्तमयस्य सत्यम् एवं जगन्मयतनो जगदाश्रितैरप्यन्यैर्निबद्धवपुषे भगवन् नमस्ते त्वद्ब्रह्मरन्ध्रपदमीश्वर विश्वकन्द चन्दांसि केशवघनास्तव केशपाशाः उल्लासिचिल्लियुगलम् ध्रुहिणस्य गेहम् पक्ष्माणि रात्रिदिवसौ सविता च नेत्रे निःशेष विश्वरचना च कटाक्षमोक्षः कर्णौ द्विषोष्वियुगलं तव नासिके त्वे लोभत्रपे च भगवन्नधरोत्तरोष्ठौ तारागणाश्च दशनाश्च मनश्च दंष्ट्रा मायाविलासहसितं श्वसितं समीरः जिह्वा जलौ वचनमीश शकुन्तपङ्क्तिः सिद्धाधयस्वरगणा मुखरन्ध्रमग्निः देवा भुजास्तनयुगन् तव धर्मदेवः पृष्टन् त्वधर्म इह देव मनुःसुधांशुः अव्यक्तमेव हृदयाम्बुजमम्बुजाक्ष कुक्षिः समुद्रनिवहा वसनन्तु सन्ध्ये शेपः प्रजापतिरसौ वृषणौ च मित्रः श्रोणीस्थलं मृगगणाः पदयोर्नखास्ते अत्युष्टसैन्धवमुखा गमनन्तु कालः विप्रादिवर्णभवनौ वदनाब्जबाहु चारूरुयुग्मचरणं करुणाम्बुदेते संसारचक्रमयि चक्रधरक्रियास्ते वीर्यं महासुरगणोऽस्थिकुलानि शैलाः नाड्यः सरित्समुदयस्तरवश्च रोमाजीयादिदौ वपुरनिर्वचनीयमीश ईदृग्जगन्मय वपुस्तव कर्मभाजां कर्मावसानसमये स्मरणीयमाहुः तस्यान्तरात्मवपुषे विमलात्मने ते वातालयाधिप नमोऽस्तु निरुन्धिरोगान् इति श्रीमन्नारायणीये विराट्देहस्य जगदात्मत्ववर्णनं नाम षष्ठं दशकं समाप्तम् नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते अथ सप्तमं दशकम् हिरण्यगर्भोत्पत्तिवर्णनं वैकुण्ठदर्शनं च एवं देव चतुर्दशात्मकजगत् रूपेण जातः पुनः तस्योध्वं खलु सत्यलोकनिलये जातोऽसि धाता स्वयं यं शंसन्ति हिरण्यगर्भमखिल त्रैलोक्यजीवात्मकं यो भूत्स्फीतरजो विकारविकसन् नानासिसृक्षारसः सोऽयं विश्वविसर्गदत्तहृदयः सम्पश्य
मानस्वयं बोधं कल्वनवाप्य विश्वविषयं चिन्ताकुलस्तस्थिवान् तावत् त्वं जगतां पते तपतपे एवं हि वैहायसीं वाणीमेनमशिश्रवश्रुतिसुखां पूर्वंस्तपः प्रेरणाम् कोऽसौ मामवदत् पुमानिति जलः पूर्णे जगन्मण्डले दिक्षुद्वीक्ष्य किमप्यनीक्षितवता वाक्यार्थमुपश्यता दिव्यौ वर्षसहस्रमाततपसा तेन त्वमाराधितः तस्मै दर्शितवानसि स्वनिलयौ वैकुण्ठमेकाद्भुतम् माया यत्र कदापि नो विकुरुते भाते जगद्भ्यो बहिः शोकक्रोधविमोहसाध्वसम्मुखा भावास्तु दूरङ्गताः सान्द्रानन्दझरी च यत्र परमज्योतिप्रकाशात्मके तत्ते धाम विभावितौ विजयते वैकुण्ठरूपौ विभो यस्मिन्नाम चतुर्भुजा हरिमणिश्यामा वददातत्विषः नानाभूषणरत्नदीपितदिशो राजद्विमानालयाः भक्तिप्राप्त तथा विधोन्नतपदा दिव्यन्ते दिव्या जनाः तत्ते धाम निरस्तवशमलम् शमलौ वैकुण्ठरूपं जयेत् नानादिव्यवधूजनैरभिवृता विद्युल्लता तुल्यया विश्वोन्मादनहृद्यगात्रलतया विद्योतिता शान्तरा त्वत्पादाम्बुजसौरभैककुतुका लक्ष्मी स्वयं लक्ष्यते यस्मिन् विस्मयनीय दिव्यविभवन् तत्ते पदं देहि मे तत्रैवं प्रतिदर्शिते निजपदे रत्नासनाध्यासितं भास्वत्कोटिलसत्किरीटकटका व्याकल्पदी प्राकृति श्रीवत्साङ्कितमात्तकौस्तुभमणिच्छायारुणं विश्वेशान्तवरूपमैक्षितविधस्तत्ते विभो भातु मे कालाम्भोदकलाय कोमलरुचि चक्रेण चक्रं दिशाम् आवृण्वानमुदारमन्दहसितस्यन्दप्रसन्नाननम् राजत्कम्बुगदारि पङ्कजधरा श्रीमद्भुजामण्डलम् स्रष्टुस्तुष्टिकरौ वपुस्तव विभो मद्रोगमुद्वासये दृष्ट्वा संभृतसम्भ्रमः कमलभोस्त्वत्पादपाथोरुहे हर्षावेशवशौ वदो निपतितः प्रीत्या कृतार्थी भवन् जानास्येव मनीषितं मम विभो ज्ञानन्तदापादय द्वैताद्वैत्यभवत्स्वरूपपरमित्याचष्टतं त्वां भजे आताम्रे चरणे विनम्रमथतम् हस्तेन हस्ते स्पृशन् भोदस्ते भविता न सर्गविधिभिर्बन्धोऽपि सञ्जायते इत्याभाष्य गिरं प्रतोष्य नितरान् तच्चित्तगूढस्वयं सृष्टौ तं समुदैरयः स भगवन् उल्लासयोल्लाघताम् इति श्रीमन्
नारायणीये हिरण्यगर्भोत्पत्तिवर्णनम् वैकुण्ठदर्शनम् च सप्तमं दशकं द्वितीयं स्कन्दं समाप्तम् नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते अथ तृतीयं स्कन्दम् अष्टमं दशकं प्रलयवर्णनं जगत्सृष्टिप्रकारवर्णनं च एवं तावत् प्राकृतप्रक्षयान्ते ब्राह्मे कल्पे याधि मे लब्धजन्म ब्रह्मा भूयः तत्त्व एवाप्यवेदान् सृष्टिं चक्रे पूर्वकल्पोपमानम् सोऽयं चतुर्युगसहस्रमितान्यहाने तावन्मिताश्च रजनीर्बहुशो निनाय निद्रात्यसौ त्वयि निलीय समं स्वसृष्टैः नैमित्तिकप्रलयमाहुरतोऽस्य रात्रिम् अस्मादृशां पुनरहर्मुखकृत्य तुल्यां सृष्टिं करोत्यनुदिनं स भवत्प्रसादात् प्राग्ब्राह्मकल्पजनुषां च परायुषान्तो सुप्तप्रबोधना समास्ति तदापि सृष्टिः पञ्चाशदब्दमधुना स्ववयोऽर्थरूपम् एकं परार्थमतिवृत्य हि वर्ततेऽसौ तत्रान्त्यराजितजनितान् कथयामि भूमन् पश्चादिनावतरणे च भवद्विलासान् दिनावसानेऽथ सरोजयोनिः सुषुप्तिकामस्त्वयि सन्निलिल्ये जगन्ति च त्वज्जठरं समीयुः तत्तेव मे कार्णवमास विश्वम् तवैव वर्षे फणिराजिशेषे जलैकशेषे भुवने स्मशेषे आनन्दसौन्द्रानुभवस्वरूपः स्वयोगनिद्रा परिमुद्रितात्मा कालाख्यशक्तिं प्रलयावसाने प्रबोधयत् एत्यादिशता किलादौ त्वया प्रसुप्तः परिसुप्तशक्तिव्रजेन तत्राखिलजीवधाम्ना चतुर्युगाणां च सहस्रमेवं त्वयि प्रसुप्ते पुनरद्वितीये कालाख्यशक्तिः प्रथमप्रबुद्धा प्राबोधयत्वां किल विश्वनाथ विबुध्य च त्वं जलगर्भशायिन् विलोकलोकानखिलान् प्रलीनान् तेष्वेव सूक्ष्मात्मतया निजान्तस्थितेषु विश्वेषु ददाथ दृष्टिम् ततस्त्वदीया दयिनाभिरन्ध्रात् उदञ्चितं किञ्चन दिव्यपद्मम् निलीननिःशेषपदार्थमाला संक्षेपरूपं मुकुलायमानम् तदेतदम्भोरुहकुड्मलन्ते कलेबरातोयपथे प्ररूढम् बहिर्निरीतं परितः स्फुरद्भिः स्वधामभिद्वान्तमलन्यकृन्तत् तं फुल्लपत्रे नितरौ विचित्रे तस्मिन् भवद्वीयधृते सरोजे सपद्मजन्मा विधिराविरासीत् स्वयं प्रबुद्धाखिलवेदराशिः अस्मिन् परात्मन्ननुपात्मकल्पे त्वमित्थमुत्थापितपद्मयोनिः अनन्तभूमा मम रोगराशिं निरुन्धि वातालय वास विष्णो।
इति श्रीमन्नारायणीये प्रलयवर्णनं जगत्सृष्टिप्रकारवर्णनं चेति अष्टमं दशकं समाप्तम्। नारायणाखिलगुरो भगवन्नमस्ते। नारायणाखिलगुरो भगवन्नमस्ते। अथ नवमं दशकं जगत्सृष्टिवर्णनम्। स्थितः स कमलोद्भवस्तव हि नाभिपङ्केरुहे कुतस्विदिदमम्बुधा उदितमित्यनालोकयन् तदीक्षणकुतूहलात् प्रतिदिनं विवृत्ताननः चतुर्वदनतामगात् विकसदष्टदृष्ट्यम्बुजाम् महानवविघूर्णितं कमलमेव तत्केवलम् विलोक्य तदुपाश्रयन्तव तनुं तु नालोकयन् क एष कमलोदरे महति निस्सहायो ह्यहम् कुतस्विदिदमम्बुजं समजनीति चिन्तामगात् अमुष्य हि सरोरुह किमपि कारणं सम्भवेत् इति स्म कृतनिश्चयः स खलु नालरन्ध्राध्वना स्वयोगबलविद्यया समवरूढवान् प्रौढधीः त्वदीयमतिमोहनन् न तु कलेबरं दृष्टवान् ततः सकलनालिका विवरमार्गगोमार्गयन् प्रयस्य शतवत्सरं किमपि नैव सन्दृष्टवान् निवृत्य कमलोदरे सुखनिषण्ण एकाग्रदीः समाधिबलमादधे भवदनुग्रहैकाग्रही शतेन परिवत्सरैर्दृढसमाधिबन्धोल्लसत् प्रबोधविशदीकृतः स खलु पद्मिनी सम्भवः अदृष्टचरमद्भुतं तव हि रूपमन्तर्दृशा व्यचष्टपरितुष्टधीर्भुजगभोगभागाश्रयम् किरीटमकुटोल्लसत्कटकहारकेयूरयुं मणिस्फुरितमेखलं सुपरिवीतपीताम्बरम् कलाय कुसुमप्रभं गलतलोलसत्कौस्तुभम् वपुस्तदयि भावये कमलजन्मने दर्शितम् श्रुतिप्रकरदर्शितप्रशरवैभव श्रीपते हरे जय जय प्रभो पदमुपैषिदिष्ट्यादृशोः कुरुष्व धियमाशु मे भुवननिर्मितौ कर्मठाम् इति द्रुहिणवर्णितः स्वगुणबं हिमा पाहि माम् लभस्व भुवनत्रयी रचन दक्षतामक्षताम् गृहाणमदनुग्रहं कुरु तपश्च भूयो विधे भवत्वखिलसाधने महि च भक्तिरत्युत्कटे त्युदीर्य गिरमादधामुदितचेतसौ वेधसाम् शतं कृततपास् ततस खलु दिव्यसंवत्सरान् अवाप्य च तपोबलम् मतिबलं च पूर्वाधिकम् उदीक्ष्य किल कम्पितः पयसि पङ्कजवायुना भवद्फलविजृम्भितः पवनपाथसि पीतवान् तवैव कृपया पुनः सरसिजेन तेनैव सह प्रकल्प्य भुवनत्रयीं प्रववृते प्रजानिर्मितौ तथाविध कृपाभरो गुरुमरुत्पुराधीश्वर
त्वमाशु परिपाहि मां गुरुदयोक्तिरैक्षितैरीक्षितैः। इति श्रीमन्नारायणीये जगत्सृष्टिवर्णनं नाम नवमं दशकं समाप्तम्। नारायणाखिलगुरो भगवन्नमस्ते। नारायणाखिलगुरो भगवन्नमस्ते। अथ दशमं दशकं सृष्टिवैविध्यवर्णनम्। वैकुण्ठवर्धितबलोत्थ भवत्प्रसादात् अम्भोजयो निरसृजत् किल जीवदेहान्। स्थास्नूनि भूरुहमयाणि तथा तिरश्चाम् जातिं मनुष्यनिवहानपि देवभेदान्। मिथ्यागृहास्मि मतिरागविकोपभीतिः अज्ञानवृत्तिमिति पञ्चविधां सृष्ट्वा उद्दामतामसपदार्थविधानदूनः तेने त्वदीयचरणस्मरणौ विशुद्ध्यै। तावत् ससर्ज मनसा सनकं सनन्दम् भूयः सनातनमुनिं च सनत्कुमारम्। ते सृष्टिकर्मणि तु तेन नियुज्यमानाः त्वत्पादभक्तिरसिका जगृहुर्नवाणीम्। तावत् प्रकोपमुदितं प्रतिरुन्धतोऽस्य भ्रूमध्यतो जनिमृढो भवदेकदेशः। नामानि मे कुरुपदानि च विरिञ्चेत्यादौ रुरोद किल तेन सरुद्रनामा। एकादशाह्वयतया च विभिन्नरूपम् रुद्रौ विधाय दहिता वनिताश्च दत्त्वा तावन्त्यदत्त च पदान्यभवत्प्रणुन्नः प्राह प्रजाविरचनाय च सादरन्तम्। रुद्राभिसृष्टभयदाकृतिरुद्रसङ्घ सम्पूर्यमाण भुवनत्रय भीतचेताः मामा प्रजासृजतपश्चरमङ्गलायेत्याचष्टताङ्कमलभूर्भवदीरितात्मा। तस्याथ सर्गरसिकस्य मरीचिरत्रिः तत्राङ्गिरा क्रतुमुनिः पुलः पुलस्त्यः। अङ्गादजायत भृगुश्च वसिष्ठदक्षौ श्रीनारदश्च भगवन् भवदङ्घ्रिसे दासः। धर्माधिकानभिसृजन्नथ कर्धमञ्च वाणीविधाय वितिरङ्गजसङ्कुलोऽभूत्। त्वद्बोधितैः सनकदक्षमुखैस्तनूजैः उद्बोधितश्च विरराम तमो विमुञ्चन्। वेदान् पुराणनिवहानपि सर्वविद्याः कुर्वन् निजानन गणाश्चतुराननोऽसौ। पुत्रेषु तेषु विनिधाय ससर्गवृद्धिम् अप्राप्नुवंस्तव पदाम्बुजमाश्रितोऽभूत्। जानुन्नुपायमथं देहमजो विभज्य स्त्रीपुंसभावमभजन्मनु तद्वधूभ्याम्। ताभ्यां च मानुषकुलानि विवर्धयंस्त्वं गोविन्द मारुतपुरेश निरुन्धिरोगान्। इति श्रीमन्नारायणीये सृष्टिवैविध्यवर्णनं नाम दशमं दशकं समाप्तम्। नारायणाखिलगुरो भगवन्नमस्ते। नारायणाखिलगुरो भगवन्नमस्ते। अथ
एकादशं दशकं सनकादीनां वैकुण्ठप्रवेशवर्णनं जय विजय शापवर्णनं हिरण्यकशिपु हिरण्याक्षोत्पत्तिवर्णनं च क्रमेण सर्गे परिवर्धमाने कदापि दिव्यासनकादयस्ते भवद्विलोकाय विकुण्ठलोकं प्रपेदिरे मारुतमन्दिरेश मनोज्ञनैश्रेयसकाननाद्यैः अनेकवापी मणिमन्दिरैश्च अनोपमन्तं भवतो निकेतं मुनीश्वराः प्रापुरतीतकक्ष्याः भवद्विदृक्षून् भवनौ विविक्षून् द्वास्थौ जयस्तान् विजयोऽप्यरुन्धाम् तेषां च चित्ते पदमापकोपः सर्वं भवत्प्रेरणयैव भूमन् वैकुण्ठलोकान्नुचितप्रचेष्टौ कष्टौ युवान् दैत्यगतिं भजेतम् इति प्रशप्तौ भवदाश्रयौ तौ हरिस्मृतिर्नोस्त्विति नेमतुस्तान् तदेतदाज्ञाय भवानवाप्तः सहैव लक्ष्म्या बहिरम्बुजाक्ष खगेश्वरां सार्पितचारुबाहुः आनन्दयंस्तान्नभिराममूर्त्या प्रसाद्य तवतो मुनीन्द्रान् अनन्यनाथावथ पार्षदौ तौ संरम्भयोगेन भवस्त्रिभिर्माम् उपेतमित्यातकृपन्यगादीः त्वदीयभृत्यावत काश्यपात्तौ सुरारिवीरावुदितौ दितौ द्वौ सन्ध्यासमुत्पादनकष्टचेष्टौ यमौ च लोकस्य यमाभिवान्यौ हिरण्यपूर्वः कशिपुः किलैकः परो हिरण्याक्ष इति प्रतीतः उभौ भवन्नाथमशेषलोकम् वृषान्यरुन्धान् निजवासनान्धौ तयो हिरण्याक्ष महासुरेन्द्रः रणाय नवाप्तवैरी भवत्प्रियां क्ष्मां सलिले निमज्य चचार गर्वाद् विनिदन् गदावान् ततो जलेशात् सदृशं भवन्तं निशम्य बभ्रामगवेशयं स्वाम् भक्तैकदृश्य सकृपानिधे त्वं निरुन्धिरोगान् मरुदालयेश इति श्रीमन्नारायणीये सनकादीनां वैकुण्ठप्रवेशवर्णनम् जय विजय शापवर्णनम् हिरण्यकशिपु हिरण्याक्षोत्पत्तिवर्णनं चेति एकादशं दशकं समाप्तं नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते अथ द्वादशं दशकं वराहावतारवर्णनं भूम्युद्धरणवर्णनं च स्वायम्भुवो मनुरथो जनसर्गशीलः दृष्ट्वा महीमसमये सलिले निमग्नाम् सृष्टारमापशरणं भवदङ्घ्रिसेवा तुष्टाशयं
मुनिजनैः सह सत्यलोके कष्टं प्रजा सृजति मय्यवनिर्निमग्ना स्थानं सरोज भव कल्पय तत् प्रजानाम् इत्येवमेष कथितो मनुना स्वयंभुः अम्भोरुहाक्ष तव पादयुगौ व्यचिन्तीत् आहा विभो जलमहन्यपिबं पुरस्तात् अद्यापि मज्जति मही किमहं करोमि इत्थं त्वदङ्घ्रियुगलं शरणै यतोऽस्य नासापुटात् समभवः शिशुकोलरूपी अङ्गुष्ठमात्रवपुरुत्पतितः पुरस्तात् भूयोत कुम्भिसदृशः समजृम्भथास्त्वम् अभ्रे तथाविधमुदीक्ष भवन्तमुच्चैः विस्मेरतां विधिरगात् सहसूनुभिः स्वैः कोऽसावचिन्त्य महिमा कितिरुत्थितो मे नासापुटात् किमु भवेदजितस्य माया इत्थौ विचिन्तयति धातरिशैलमात्रः सद्यो भवन् किल जगर्जितघोरघोरम् तन्ते निनादमुपकर्ण्य जनस्तपस्थाः सत्यस्थिताश्च नुनुवुर्भवन्तम् तत्स्तोत्रहर्षुलमना परिणत्य भूयः तोयाशयौ विपुलमूर्तिरवातरस्त्वम् ऊर्ध्वप्रसारि परिधूम्रविधूतरोमा प्रोक्षिप्तवालधिरवाङ्मुखघोरगोणः तूर्णप्रदीनजलदः परिघूर्णदक्ष्णा स्तोतॄन् मुनीन् नवतेरिथत्वम् अन्तर्चलन्तदनुसङ्कुलनक्रचक्रं भ्राम्यत्तिमिङ्गिलकुलं कलुषोन्मिमालम् आविश्य भीषणरवेण रसातलस्थान् आकम्पयन् वसुमती मगमेशयस्त्वम् दृष्ट्वाथ दैत्यहतकेन रसातलान्ते संवेशितां झटिति कूटकिटिर्विभो त्वम् आभातुकान् विगणय्य सुरारिखेटान् दंष्ट्राङ्कुरेण वसुधा मदधाः सलीलम् अभ्युद्धरन्नतधरान् दशनाग्रलग्नमस्ताङ्कुराङ्कित इवाधिकपीवरात्मा उद्धूतघोरसलिला जलधेरुदञ्चन् क्रीडा वराहवपुरीश्वर पाहि रोगात् इति श्रीमन्नारायणीये वर्णनं भूम्युद्धरणवर्णनं चेति 12ं दशकं समाप्तं। नारायणाखिलगुरो भगवन्नमस्ते। नारायणाखिलगुरो भगवन्नमस्ते। अथ 13ं दशकं हिरण्याक्षवधवर्णनम्। हिरण्याक्षं तावत् वरद भवदन्वेषणपरम् चरन्तं सावर्ते पयसि निजजङ्घापरिमिते भवद्भक्तो गत्वा कपटपटुधीर्नारदमुनिः शनैरोचे नन्दन् दनुजमतिनिन्दं स्तव बलम्। तमायावी विष्णोर्
हरति भवदीयां वसुमतीं प्रभो कष्टं कष्टं किमिदमिति तेनाभिगदितः न दन्त्वासौ क्वासा इति स मुनिना दर्शितपथः भवन्तं सम्प्रापद्धरणिधरमुद्यन्तमुदकात् अहो आरण्योऽयं मृग इति हसन्तं बहुतरैः दुरुक्षैर्विध्यन्तं दितिसुतमवज्ञाय भगवन् महीं दृष्ट्वा दंष्ट्रा शिरसि चकितां स्वेन महसा पयोधावादाय प्रसभमुदयुङ्क्ता मृदविधौ गदापाणौ दैत्ये त्वमपि हि गृहीतोन्नतगदः नियुद्धेन क्रीडन् खटखटरवोद्घुष्टवियता प्रणालोकौत्सुक्यान् मिलति सुरसङ्ख्ये द्रुतममुम् निरुन्ध्या सन्ध्यातः प्रथममिति दात्रा जगदिशे गदोन्मत्ते तस्मिन् स्तव खलु गदायान्दिति भुवः गदाघाता धूमौ झटिति पतितायामहः होः मृदुस्मेरास्यस्त्वं दनुजकुलनिर्मूलनचणम् महाचक्रं स्मृत्वा करभुवि दधानोरुरुचिषे ततः शूलङ्कालप्रतिमऋषि दैत्ये विसृजति त्वयि छिन्दत्येन करकलितचक्रप्रहरणात् समारुष्टो मुष्ट्या स खलु वितुदं स्वां समतनोत् गलन्माये मायास्त्वयि किल जगन्मोहनकरी भवच्चक्रज्योतिष्कणलवनिपातेन विधुते ततो मायाचक्रे विततघनरोषान्धमनसं गरिष्ठाभिर्मुष्टिप्रहृतिभिरभिघ्नन्तमसुरं स्वपादाङ्गुष्ठेन श्रवणपदमूले निरवधिः महाकायः सोऽयं तव चरणपात्तप्रमथितः गलद्रक्तो वक्त्रादपतदृशिभिः श्लाघितहतिः तदा त्वामुद्दामप्रमदभरविद्योतिहृदयाः मुनीन्द्राः सान्द्राभिस्तुतिभिरनुमन्नध्वरतनुम् क्वचिच्छन्दो रोमस्वपि कुशगणश्चक्षुषि घृतम् चतुर्होतारोङ्घ्रौ सृगमपि वदने चोदर इडा स्रगपि वदने चोदर इडा ग्रहा जिह्वायान्ते परपुरुषकर्णे च चमसाः विभो सोमो वीर्यौ वरदगलदेशेऽप्युपसदः मुनीन्द्रैरित्यादिस्तवन स्तवनमुखरैर्मोदितमनाः महीयस्यामूर्त्या विमलतरकीर्त्या च विलसन् स्वजीष्ण्यं सम्प्राप्तः सुखरसविहारी मधुरिपो निरुन्ध्यारोगं मे सकलमपि वातालयपते इति श्रीमन्नारायणीये हिरण्याक्षवधवर्णनं नाम त्रयोदशं दशकं समाप्तम् नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते अथ चतुर्दशं दशकं कपिलोपाख्यानम् तमनुस्मृततावकाङ्घ्रियुग्मः
समनुः पङ्कजसम्भवाङ्गजन्म निजमन्तरमन्तरायहीनं चरितन्ते कथयन् सुखन्निनाय समये खलु तत्र कर्दमाख्यः द्रुहिणच्छाय भवस्तदीयवाचा धृतसर्गरसो निसर्गरम्यं भगवं स्वामयुतं समासिषेवे गरुडोपरि कालमेघकम्रं विलसत्केलिसरोजपाणिपद्मम् हसितो लसिताननौ विभो त्वं वपुराविष्कुरुषे स्म कर्दमाय सुवते पुलकावृताय तस्मै मनुपुत्री दहितानवापि पुत्रीः कपिलं च सुतं स्वमेव पश्चात् स्वगतिं चाप्यनुगृह्य निर्गतो भूः समनुष्यतरूपया महिष्या गुणवत्या सुतया च देवहूत्या भवदीरितनारदोपदिष्टः समगात् कर्दममागतिप्रतीक्षम् मनुनोपहृतां च देवहूतिं तरुणीरत्नमवाप्य कर्दमोऽसौ भवदर्चन निर्वृतोऽपि तस्यां दृढशुश्रूषणया दधौ प्रसादम् स पुनस्त्वदुपासनप्रभावात् दहिता कामकृते कृते विमाने वनिताकुलसङ्कुलो नवात्मा व्यहरद्देवपथेषु देवहूत्या शतवर्षमथप्यतीत्य सोऽयं नवकन्या समवाप्य धन्यरूपाः वनयानं समुद्यतोऽपि कान्ता हितकृत्वज्जननोत्सुकोऽन्यवात्सीत् निजभर्तृगिरा भवन्निषेवा निरतायामथ देवदेवहूत्याम् कपिलस्त्वमजायथा जनानां प्रथयिष्यन् परमात्मसत्त्वविद्याम् वनमेयुषि कर्दमे प्रसन्ने मत सर्वस्वमुपादिशन् जनन्यै कपिलात्मकवायुमन्दिरेश त्वरितं त्वं परिपाहि मां गधौघात् इति श्रीमन्नारायणीये कपिलोपाख्यानं नाम चतुर्दशं दशकं समाप्तं। नारायणाखिलगुरो भगवन्नमस्ते। नारायणाखिलगुरो भगवन्नमस्ते। अथ पञ्चदशं दशकं कपिलोपदेशः। मतिरिह गुणसक्ता बन्धकृत्येष्वसक्ता त्वमृतकृदुपरुन्धे भक्तियोगस्तु शक्तिं महदनुगमलभ्या भक्तिरेवात्र साध्या कपिलतनुरिति त्वं देवहूत्यै न्यगादीः प्रकृतिमहदहङ्काराश्च मात्राश्च भूतान् न्यपिहृदपि दशाक्षी पूरुषः पञ्चविंशः इति विदितविभागो मुच्यते सौ प्रकृत्या कपिलतनुरिति त्वं देवहूत्यै न्यगादीः प्रकृतिगतगुणौघैर्नाच्यते पूरुषोऽयं यदि तु सजति सत्तस्यां तद्गुणास्त्वं भजेरन् मदनुभजन तत्त्वालोचनैः साप्यपेयात् कपिलतनुरिति त्वं देवहूत्यै न्यगादीः विमलमतिरुपात्यैरासनाद्यैर्मदङ्गम् गरुडसमधिरूढं दिव्यभूषायुधाङ्कम्
रुचितुलिततमालं शीलयेतानुवेलं कपिलतनुरिति त्वं देवहूत्यैन्यगादीः मम गुणगणलीला कर्णनैकीर्तनाद्यैः महिषुरसरिदोषप्रख्यचित्तानुवृत्तिः भवति परमभक्तिः सा हि मृत्योर्विजेत्री कपिलतनुरिति त्वं देवहूत्यैन्यगादीः अहह बहुलहिंसा सञ्चितार्थैकुटुम्बं प्रतिदिनमनुपुष्णन् श्रीजितो बाललाली विशतिः गृहसक्तो यातनां मय्यभक्तः कपिलतनुरिति त्वं देवहूत्यैन्यगादीः युवति जठरखिन्नो जातबोधोऽप्यकाण्डे प्रसवगलितबोधः पीडयोल्लङ्घ्य बाल्यम् पुनरपि बत मुह्यत्येव तारुण्यकाले कपिलतनुरिति त्वं देवहूत्यैन्यगादीः पितृसुरगणयाजी धार्मिको यो गृहस्थः स च निपतति काले दक्षिणाध्वोपगामी महि निहितमकामं कर्म तु दक्पथार्थं कपिलतनुरिति त्वं देवहूत्यैन्यगादीः इति सुविदितवेद्यान् देवहे देवहूतिं कृतनुतिमनुगृह्य त्वन्गतो योगिसङ्घैः विमलमतिरथौसौ भक्तियोगेन मुक्ता त्वमपि जनयितार्थौ वर्तसे प्रागुदीच्याम् परम किमु बहुक्त्या त्वत्पदाम्भोज भक्तिं सकलभयविनेत्रीं सर्वकामोपनेत्रीं वदसि खलु दृढं त्वं तद्विधूयामयान्मे गुरुपवनपुरेश त्वय्युपाधत्स्व भक्तिम् इति श्रीमन्नारायणीये कपिलोपदेशं नाम पञ्चदशं दशकं तृतीयस्कन्धं समाप्तम् नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते।